श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओम एकभोगायै नमः. श्रीमद्देवी भागवत महापुराण மூல பாராயணம் ஸ்கந்தம் 5 அத்தியாயம் 15. ஸ்ரீதேவி புரிந்த பெரும் போர். ஓம் நம சண்டிகாயை. व्यासोवाच तौ तया निहतौ श्रुत्वा महिषो विस्मयान्वितः प्रेषयामास दैदेयां महाबलान् असिलोमपिटालाख्य प्रमुखान् युद्धदुर्मदान् सैन्येन महता युद्धान् सायुधान् सपरिच्छदान् ते तत्र तदृशुर्देवीं सिंहस्योपरि संस्थिताम् अष्टादशभुजां दिव्यां खड्गकेटकधारिणीम् असिलोमाग्रतो गत्वा तामुवाच हसन्निव विनया वनतः शान्तो देवीं दैत्यवदोद्यताम्. असिलोमोवाच देवी ब्रूहि वचः सत्यं किमर्थमिह सुन्दरी आगदासि किमर्थं वा हंसी दैत्यान् निरागसः कारणं कथयाद्यत्वं त्वया सन्धिं करोम्यहं काञ्चन मणिरत्नानि भाजनानि वराणि च यानीच्छसि वरारोहे गृहीत्वा गच्छ माचिरं किमर्थं युद्धकामासि दुःखसन्तापवर्धनं कथयन्ति महात्मानो युद्धं सर्वसुखापहं कोमलेतीव देहे पुष्पगाता सहे वृषं किमर्थं शस्त्रसम्पादान् सहसीति विस्मये चातुर्यस्य बलं शान्तिः सततं सुखसेवनं तत्किमर्थं दुःखहेतुं सङ्ग्रामं कर्तुमिच्छसे तत्सुखं द्विविधं प्रोक्तं नित्यानित्यप्रभेदतः आत्मज्ञानं सुखं नित्यं नित्यं भोगजं स्मृतं नाशात्मकं तु तत्याज्यं वेदशास्त्रार्थचिन्तकैः सौगदानां मतं चेत्त्वं स्वीकरोषि वरानने तथापि यौवनं प्राप्य भुङ्क्ष्व भोगाननुत्तमान् परलोकस्य सन्देहो यदि ते कृशोदरी स्वर्गभोगपरा नित्यं भवभामिनि भूतले अनित्यं यौवनं देहे ज्ञात्वेति सुकृतं चरेत् परोपदापनं कार्यं वर्जनीयं सदा बुधैः अविरोधेन कर्तव्यं धर्मार्थकामसेवनं तस्मात् त्वमपि कल्याणी मतिं धर्मे सदा कुरु दया धर्मोस्य देहोऽस्ति सत्ये प्राणा प्रकीर्तिताः तस्माद्धया तथा सत्यं रक्षणीयं सदा बुधैः कारणं वद शुश्रोणि दानवानां वदेतव देव्युवाच त्वया पृष्टं महाबाहो किमर्थमिह चागता तदहं सम्प्रवक्ष्यामि हनने च प्रयोजनं विचारामि सदा दैत्य सर्वलोकेषु सर्वदा न्यायान् यायौ च भूतानां पश्यन्ति साक्षिरूपिणी न मे कदापि भोगेच्छा न लोभो न च वैरिता धर्मार्थं विचरामि यत्र संसारे साधुरक्षणं व्रतमे तत्तु नियतं भालयामि निजं सदा साधूनां रक्षणं युगे युगे तानेवाहमवतारान् बिभर्जि च महिषस्तु दुराचारो देवान् वै हन्तुमुद्यतः ज्ञात्वाहं तद्वतार्थं भोः प्राप्तास्मि राक्षसाधुना तं हनिष्ये दुराचारं सुरशत्रुं महाबलं गच्छ वा तिष्ठकामं त्वं सत्यमेतदुदाहृतं ब्रूहि वा तं दुरात्मानं राजानं महिषीसुतं किमन्यान् प्रेषयस्तत्र स्वयं युद्धं कुरुष्वः सन्धिञ्चेत् कर्तुमिच्छास्ति राज्ञस्तव मया सह सर्वे गच्छन्तु पातालं वैरं त्यक्त्वा यथा सुखं देवद्रव्यं तु यत्किञ्चित् धृतं जित्वा रणे सुरान् तत्त्वायान् असिलोमोवाच श्रुतं
तेऽद्य पिटालाख्ये भवान्या कथितं च यत् एवं गते किं कर्तव्यो विग्रहः सन्धिरेव वा पिटालाख्योवाच न सन्धि कामोऽस्ति नृपोऽभिमानी युद्धे च मृत्युं नियतं हि जानन् दृष्ट्वा हतान् प्रेरयते तदास्मान् दैवं हि कोऽतिक्रमितुं समर्थः गत्वा कथं तस्य पुरस्त्वया च मयापि वक्तव्यमिदं कठोरं गच्छन्तु पातालमिदच्च सर्वे तद्वादरत्नानि धनं सुराणां न फल्गुवाक्यै प्रतिबोधनीयो राजा तु वीरैरिति नीतिशास्त्रम् न नूनं तत्र गन्तव्यं हितं वा वक्तुमादरात् प्रष्टुं वापि गते राजा कोपयुक्तो भविष्यति इति संचिन्त्य कर्तव्यं युद्धं प्राणस्य संशये स्वामि कार्यं परं मत्वा मरणं तृणवत्तता व्यासोवाच इति संचिन्त्य तौ वीरौ संस्थितौ युद्धतत्परौ धनुर्बाणधरौ तत्र सन्नद्धौ रथसङ्गतौ प्रथमं तु पिटालाख्यः सप्त बाणान् मुमोचः असिलो मास्थितो दूरे प्रेक्षकः परमात्रवित् सिच्छेदतां तथा प्राप्तानम्बिका स्वशरैश्वरान् पिटालाख्यं त्रिभिर्बाणैः जघान च शिलाशिदैः प्राप्य बाणव्यतां दैत्य बिडालाख्यं हतं दृष्ट्वा रणे शक्तिशरोत्करैः असिलोमधनुष्पाणिः संस्थितो युद्धतत्परः ऊर्ध्वं सव्यं करं कृत्वा तामुवाचमिदं वचः देवी जानामि मरणं दानवानां दुरात्मनां तथापि युद्धं कर्तव्यं पराधीनेन वै मया महिषो मन्दबुद्धिश्च न जानाति प्रिया प्रिये तदग्रेणैव वक्तव्यं हितं चैवाप्रियं मया मर्तव्यं वीरधर्मेण शुभं वाप्यशुभं भवेद दैवमेव परं मन्ये तिक्पौरुषमनर्थकं पतन्ति दानवातूर्णं तव बाणहता भुवि इत्युक्त्वा हरवृष्टिं स चकार दानवोत्तमाः देवी अन्यैर्विव्यादतं तूर्णामशीलो मानमाशुकैः वीक्षितामरसङ्गैश्च गोप पूर्णानना तदा शुशुभे दानवः कामं बाणैर्विद्धधनुक्किलश्रवद्रुतिरधारः स प्रफुल्ल किं शुको यथा अशिलोमागतां कुर्वी लौहीमुद्यमे वेगतः दुद्रावचण्डिकां कोपात् सिंहं मूर्ध्नि जगानः सिंहोऽपि नकरागातैस्तं ददार भुजान्तरे अगणय्य गताघातं कृतं तेन पलीयसा उत्पत्त्यतरसा दैत्यो गदापाणिसुदारुणः सिंहमूर्ध्नि समारुह्य जघान कदयाम्बिकां छिन्ने शिरसि दैत्येन्द्रः पपाद तरसाक्षितो हाहाकारो महानासीत् सैन्ये तस्य दुरात्मनः जयदेवीति देवातां दुष्टुर्जगदम्बिकां देवदुन्दुभयो नेदुः जगुच्छ नृपकिन्नराः निगतौ दानवो वीक्ष्य पतितौ चरणाङ्गणे निगता सैनिका सर्वे तत्र केसरिणा बलात् भक्षिताश्च तथा केचिन्निःशेषं दत्रणं कृतं भग्ना केचित् गता मन्दा महिषं प्रति दुःखिताः शुक्रुषु ऋतुतुश्चैव त्राहि त्रहीति भाषणैः असिलोमपिटालाख्यौ निहतौ नृपसत्तम अन्ये ये सैनिका राजन् सिंहेण पक्षिताक्षते एवं ब्रुवन्तो तच्छ्रुत्वा वचनं तेषां महिषो दुर्मनास्तथा बभूव चिन्ताकुलितो विमना दुःखसंयुतः इति श्रीमद्देवी भागवतमहापुराणे अष्टादशसहस्रयां संहितायां पञ्चमस्कन्धे असिलोमपिट्टालवधवर्णनं नाम पञ्चदशोऽध्यायः। ओं श्रीजगदम्बार्पणमस्तु।